ॐ श्री गणेशाय नमः। सूर्यकवचस्य याज्ञवल्क्य उवाच शृणुष्व मुनिशार्दूल सूर्यस्य कवचं शुभम् शरीरारोग्यदं दिव्यं सर्वसौभाग्यदायकं देदीप्यमानं मुकुटं स्फुरन्मकरकुण्डलम् ध्यात्वा सहस्रकिरणं श्रोत्रमेतदुदीरयेत् शिरो मे भास्करः पातु ललाटे मे अमे द्युतिः नेत्रे दीनमणिः पातु श्रवणे वासरेश्वरः घ्राणं धर्मघृणिः पातु वदनं वेदवाहनः जिह्वा मे मादनः पातु कण्ठं मे सुरवन्दितः स्कन्धौ प्रभाकरं पातु वक्षः पातु जनप्रियः पातु पादौ द्वादशात्मा सर्वाङ्गं सकलेश्वर सूर्यरक्षात्मकं स्तोत्रं लिखित्वा भुर्जपत्रके दधाति यः करे तस्य वसगा सर्वसिद्धयः सुसन्नातो यो जपे सम्यक् योधीते स्वस्थमानसः सरोगमुक्तो दीर्घायुः सुखं पुष्टिं च विन्दति। इति श्रीमाद्यावल्क्यमुनिविरचितं सूर्यकवचस्तोत्रं सम्पूर्णम्। ॐ श्री गणेशाय नमः। सूर्यकवचस्य याज्ञवल्क्य उवाच शृणुष्व मुनिशार्दूल सूर्यस्य कवचं शुभम् शरीरारोग्यदं दिव्यं सर्वसौभाग्यदायकं देदीप्यमानं मुकुटं स्फुरन्मकरकुण्डलम् ध्यात्वा सहस्रकिरणं श्रोत्रमेतदुदीरयेत् शिरो मे भास्करः पातु ललाटे मे अमे द्युतिः नेत्रे दीनमणिः पातु श्रवणे वासरेश्वरः घ्राणं धर्मघृणिः पातु वदनं वेदवाहनः जिह्वा मे मादनः पातु कण्ठं मे सुरवन्दितः स्कन्धौ प्रभाकरं पातु वक्षः पातु जनप्रियः पातु पादौ द्वादशात्मा सर्वाङ्गं सकलेश्वर सूर्यरक्षात्मकं स्तोत्रं लिखित्वा भुर्जपत्रके दधाति यः करे तस्य वसगा सर्वसिद्धयः सुसन्नातो यो जपे सम्यक् योधीते स्वस्थमानसः सरोगमुक्तो दीर्घायुः सुखं पुष्टिं च विन्दति। इति श्रीमाद्यावल्क्यमुनिविरचितं सूर्यकवचस्तोत्रं सम्पूर्णम्। ॐ श्री गणेशाय नमः। सूर्यकवचस्य याज्ञवल्क्य उवाच शृणुष्व मुनिशार्दूल सूर्यस्य कवचं शुभम् शरीरारोग्यदं दिव्यं सर्वसौभाग्यदायकं देदीप्यमानं मुकुटं स्फुरन्मकरकुण्डलम् ध्यात्वा सहस्रकिरणं श्रोत्रमेतदुदीरयेत् शिरो मे भास्करः पातु ललाटे मे अमे द्युतिः नेत्रे दीनमणिः पातु श्रवणे वासरेश्वरः घ्राणं धर्मघृणिः पातु वदनं वेदवाहनः जिह्वा मे मादनः पातु कण्ठं मे सुरवन्दितः स्कन्धौ प्रभाकरं पातु वक्षः पातु जनप्रियः पातु पादौ द्वादशात्मा सर्वाङ्गं सकलेश्वर सूर्यरक्षात्मकं स्तोत्रं लिखित्वा भुर्जपत्रके दधाति यः करे तस्य वसगा सर्वसिद्धयः सुसन्नातो यो जपे सम्यक् योधीते स्वस्थमानसः सरोगमुक्तो दीर्घायुः सुखं पुष्टिं च विन्दति। इति श्रीमाद्यावल्क्यमुनिविरचितं सूर्यकवचस्तोत्रं सम्पूर्णम्। ॐ श्री गणेशाय नमः।
सूर्यकवचस्य याज्ञवल्क्य उवाच शृणुष्व मुनिशार्दूल सूर्यस्य कवचं शुभं शरीरारोग्यदं दिव्यं सर्वसौभाग्यदायकं देदीप्यमानं मुकुटं स्फुरन्मकरकुण्डलं ध्यात्वा सहस्रकिरणं श्रोत्रमेतदुदीर्येत् शिरो मे भास्करः पातु ललाटे मे अमेद्युतिः नेत्रे दीनमणिः पातु श्रवणे वासरेश्वरः घ्राणं धर्मघृणिः पातु वदनं वेदवाहनः जिह्वां मे मादनः पातु कण्ठं मे सुरवन्दितः स्कन्धौ प्रभाकरं पातु वक्षः पातु जनप्रियः पातु पादौ द्वादशात्मा सर्वाङ्गं सकलेश्वर सूर्यरक्षात्मकं स्तोत्रं लिखित्वा भुजपत्रके दधाति यः करे तस्य वसगा सर्वसिद्धयः सुसन्नातो यो जपेत् सम्यक् योधीते स्वस्थमानसः सरोगमुक्तो दीर्घायुः सुखं पुष्टिं च विन्दति इति श्रीमाद्यावल्क्यमुनिविरचितं सूर्यकवच स्तोत्रं सम्पूर्णम्। ॐ श्रीगणेशाय नमः। सूर्यकवचस्य याज्ञवल्क्य उवाच शृणुष्व मुनिशार्दूल सूर्यस्य कवचं शुभं शरीरारोग्यदं दिव्यं सर्वसौभाग्यदायकं देदीप्यमानं मुकुटं स्फुरन्मकरकुण्डलं ध्यात्वा सहस्रकिरणं श्रोत्रमेतदुदीर्येत् शिरो मे भास्करः पातु ललाटे मे अमेद्युतिः नेत्रे दीनमणिः पातु श्रवणे वासरेश्वरः घ्राणं धर्मघृणिः पातु वदनं वेदवाहनः जिह्वां मे मादनः पातु कण्ठं मे सुरवन्दितः स्कन्धौ प्रभाकरं पातु वक्षः पातु जनप्रियः पातु पादौ द्वादशात्मा सर्वाङ्गं सकलेश्वर सूर्यरक्षात्मकं स्तोत्रं लिखित्वा भुजपत्रके दधाति यः करे तस्य वसगा सर्वसिद्धयः सुसन्नातो यो जपेत् सम्यक् योधीते स्वस्थमानसः सरोगमुक्तो दीर्घायुः सुखं पुष्टिं च विन्दति इति श्रीमाद्यावल्क्यमुनिविरचितं सूर्यकवच स्तोत्रं सम्पूर्णम्। ॐ श्रीगणेशाय नमः। सूर्यकवचस्य याज्ञवल्क्य उवाच शृणुष्व मुनिशार्दूल सूर्यस्य कवचं शुभं शरीरारोग्यदं दिव्यं सर्वसौभाग्यदायकं देदीप्यमानं मुकुटं स्फुरन्मकरकुण्डलं ध्यात्वा सहस्रकिरणं श्रोत्रमेतदुदीर्येत् शिरो मे भास्करः पातु ललाटे मे अमेद्युतिः नेत्रे दीनमणिः पातु श्रवणे वासरेश्वरः घ्राणं धर्मघृणिः पातु वदनं वेदवाहनः जिह्वां मे मादनः पातु कण्ठं मे सुरवन्दितः स्कन्धौ प्रभाकरं पातु वक्षः पातु जनप्रियः पातु पादौ द्वादशात्मा सर्वाङ्गं सकलेश्वर सूर्यरक्षात्मकं स्तोत्रं लिखित्वा भुजपत्रके दधाति यः करे तस्य वसगा सर्वसिद्धयः सुसन्नातो यो जपेत् सम्यक् योधीते स्वस्थमानसः सरोगमुक्तो दीर्घायुः सुखं पुष्टिं च विन्दति इति श्रीमाद्यावल्क्यमुनिविरचितं सूर्यकवच स्तोत्रं सम्पूर्णम्।